శ్రీ గురుభ్యో నమః. హరి ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాం ఉపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణస్పతాన శృण्वन्नोतिमस्येदसाधनं प्रणो देवी सरस्वती वाचभिर्वाचिनीवती दीनामभित्रयवतो गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् भ्रातरग्निं भ्रातरिन्द्रगं हवामहे आधर्मित्रावरुणः भ्रातरश्विनः राधरजुतं भूषणं ब्रह्मणस्पतिं राधः सोमोदरुद्रगं हुवेम राधरजुतभगमुग्रगं हुवेम अयं पुत्रमतिधेर्षो विदर्थात् आर्द्रसिद्ध्यं मन्यमानस्तुरश्च राजा सिद्ध्यं भगं वक्षेभ्यः भगः प्रणेधर्भगः सत्यराजः भगे मान्धियमुत भददन्नः भगः प्रणोचनयगो विरश्वैः भगः प्रवर्हवन्तस्यामः उदेधानीं भगवन्तस्यामः उदप्रबुद्धोदमध्येन्न उदोदिता भगवन् सूर्यश्च वयं देवानागुं शुमतौष्यामः भग एव भगवागुमस्तु देवाः तेन वयं भगवन्तस्यामः तुं त्वा भगः सर्वहिद्यो हवीमि षणो भगपुरयेताववेह समुद्भरा योषसो नमन्था दधिघ्रावे वरुचये भताय अर्वाचीर्णं वसुविधं वहन्यः रसमिवाश्वाभाजिनः वहन्तर्अश्वामतीर्गौमतीर्नौषासः वीरमतीर्सतमुच्चन्तु भद्राः रथं दुहानागुं विश्वधप्रवीणाः यूयं पादस्वस्तिभिः सदा नः यो माग्नेर्भागिरगुं सन्तमता भागुं शिखीर्षति अभागमग्नेतं कुरु मामग्नेर्भागिनं कुरु ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषत्तद्विश्वोपजीवति अधिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाग्नेहं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मेतत्त्वं नारायणः परः नारायणपरोऽध्यात्मध्यानं नारायणः परः यश्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम् पद्मघोषप्रतीकाशुकं हृदयं चाप्यदामखम् अधोनिश्चापितस्यान्तेनाभ्यामुपरितिष्ठते ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्थलं भत्याघोषसन्निभं तस्यान्ते सुशिलगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः स्वग्रभग्वभजन् तिष्ठन्नाहारमजरकविः दर्यगोर्धमदस्याहीरश्मयस्तस्य सन्तता सन्धावयतु स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणीयोऽर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्धुल्लेखे भवाश्वरः नीवारशूकवत्तन्भे भीताभास्वच्छणूपमा तस्य शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिव स हरिः सेन्द्र त्रोक्षरः परमश्वराढ हृदगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेदं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् ओम योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति
चंद्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वापामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वापामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वाग्निरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असो वै तपन्नपामायतनम् आयतनवान् भवति योमुष्यतपदायतनं वेद आयतनवान् भवति आपो वामुष्यतपदायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चंद्रमा वापामायतनम् आयतनवान् भवति यश्चंद्रमसायतनं वेद आयतनवान् भवति आपो वै चंद्रमसायतनम् आयतनवान् भवति एवं वेद वेद आयतनवान् भवति नक्षत्राणि वापामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वापामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यत् संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योऽप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठति राजाधिराजाय प्रसीयसाहिने नमो वयं वैः श्रवणाय गुर्महे तमे कामान् कामकामाय मह्यं कामेश्वरो वैः श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। ओम शांति शांति समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु। शांति शांति शांतिः। श्री गुरुभ्यो नमः। हरि ओम। गणेश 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 नमो नमामि गणपतियो। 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 नमामि गणपतियो
రక్షించే అవతార స్వామి అయ్యప్ప స్వామి అయ్యప్ప స్వామి అయ్యప్ప రాజేశాం పాండురంగ విఠలే రకుమారి రాజేశాం పాండురంగ విఠలే రకుమారి పాండురంగ పురంధర విఠలే రకుమారి రాజేశాం పాండురంగ విఠలే రకుమారి పాండురంగ పురంధర విఠలే రకుమారి పాండురంగ పురంధర విఠలే రకుమారి రాజేశాం పాండురంగ విఠలే రకుమారి పాండురంగ పురంధర విఠలే రకుమారి రాజేశాం పాండురంగ విఠలే రకుమారి పాండురంగ పురంధర విఠలే రకుమారి పాండురంగ పురంధర విఠలే రకుమారి రాధేశ్యాం పాండురంగ విఠలే రకుమారి శాంతి శాంతి సమస్తలోకా సుఖినో భవంతు సమస్తలోకా సుఖినో భవంతు సమస్తలోకా సుఖినో భవంతు శాంతి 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 జై బోలో భగవాన్ శ్రీ సత్య సాయి బాబా జీ की